श्रीनारायण हृदयम् अस्य श्रीनारायण हृदय स्तोत्र महामन्त्रस्य भार्गव ऋषिः अनुष्टुप् छन्दः लक्ष्मीनारायणो देवता नारायण प्रीत्यर्थे जपे विनियोगः। अथ ध्यानम्। उद्यदादित्य संकाशम् पीतवासम् चतुर्भुजम् शङ्खचक्रगदापाणिम् ध्यायेल्लक्ष्मीपतिम् हरिम्। त्रैलोक्याधारचक्रम् तदुपरि कमठम् तत्र चानन्दभोगी तन्मध्ये भूमिपद्माङ्कुशशिखरदलम् कर्णिकाभूतमेरुम् तत्रत्यम् शान्तमूर्तिम् मणिमयमकुटम् कुण्डलोद्भासिताङ्गम् लक्ष्मीनारायणाख्यम् सरसिजनयनम् सन्ततम् चिन्तयामः। अस्य श्रीनारायण हृदय स्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः नारायणो देवता नारायण प्रीत्यर्थे जपे विनियोगः। नारायणः परम् ज्योतिरात्मा नारायणः परः नारायणः परम् ब्रह्म नारायण नमोऽस्तुते। नारायणः परो देवो दाता नारायणः परः नारायणः परो ध्याता नारायण नमोऽस्तुते। नारायणः परम् धाम ध्यानम् नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तुते। नारायणः परो देवो विद्या नारायणः परः विश्वम् नारायणः साक्षात् नारायण नमोऽस्तुते। नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तुते। रविर्नारायणस्तेजश्चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोऽस्तुते। नारायण उपास्य स्याद्गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते। नारायणः फलम् मुख्यम् सिद्धिर्नारायणः सुखम् हरिर्नारायणः शुद्धिर्नारायण नमोऽस्तुते। निगमावेदितानन्दकल्याणगुणवारिधे नारायण नमस्तेऽस्तु नरकार्णवतारक जन्म मृत्युजरा व्याधि पारतन्त्र्यादिभिः सदा दोषैरस्पृष्टरूपाय नारायण नमोऽस्तुते। वेदशास्त्रार्थविज्ञान साध्यभक्त्येकगोचर नारायण नमस्तेऽस्तु मामुद्धर भवार्णवात् नित्यानन्दमहोदार परात्पर जगत्पते। नारायण नमस्तेऽस्तु मोक्षसाम्राज्यदायिने आब्रह्मस्तम्भपर्यन्तमखिलात्ममहाश्रया
सर्वभूतात्मभूतात्मन्नारायण नमोऽस्तु ते। पालिता शेषलोकाय पुण्यश्रवणकीर्तना नारायण नमस्तेऽस्तु प्रलयोदकशायिने। निरस्त सर्वदोषाय भक्त्यादिगुणदायिने नारायण नमस्तेऽस्तु त्वाम् विना न हि मे गतिः। धर्मार्थकाममोक्षाख्य पुरुषार्थप्रदायिने नारायण नमस्तेऽस्तु पुनस्तेऽस्तु नमो नमः। अथ प्रार्थना। नारायण त्वमेवासीदहराख्ये हृदि स्थितः। प्रेरिता प्रेर्यमाणानाम् त्वया प्रेरितमानसः। त्वदाज्ञाम् शिरसा कृत्वा भजामि जनपावनम्। नानोपासनमार्गाणाम् भवकृद्भावबोधकः। भावार्थकृद्भवातीतो भवसौख्यप्रदो मम। त्वन्मायामोहितम् विश्वम् त्वयैव परिकल्पितम्। त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी। त्वमेव ताम् पुरस्कृत्य मम कामान् समर्थय। न मे त्वदन्यस्त्रातास्ति त्वदन्यम् न हि दैवतम्। त्वदन्यम् न हि जानामि पालकम् पुण्यवर्धनम्। यावत् सांसारिको भावो मनस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वथा सर्वदा विभो। पापिनामहमेकाग्र्यो दयाळूनाम् त्वमग्रणीः। दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये। त्वयाहम् नैव सृष्टश्चेन्न स्यात् तव दयालुता। आमयो वा न सृष्टश्चेदौषधस्य वृथोदयः। पापसङ्गपरिश्रान्तः पापात्मा पापरूपधृक्। त्वदन्यः कोऽत्र पापेभ्यस्त्रातास्ति जगतीतले। त्वमेव माता च पिता त्वमेव। त्वमेव बन्धुश्च सखा त्वमेव। त्वमेव सेव्यश्च गुरुस्त्वमेव। त्वमेव सर्वम् मम देवदेव। प्रार्थनादशकम् चैव मूलाष्टकमतः परम्। यः पठेत् शृणुयान्नित्यम् तस्य लक्ष्मी स्थिरा भवेत्। नारायणस्य हृदयम् सर्वाभीष्टफलप्रदम्। लक्ष्मीहृदयकम् स्तोत्रम् यदि चैतद्विना कृतम् तत्सर्वम् निष्फलम् प्रोक्तम् लक्ष्मीः क्रुध्यति सर्वदा। एतत्सङ्कलितम् स्तोत्रम् सर्वाभीष्टफलप्रदम्। जपेत् सङ्कलितम् कृत्वा सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयमादौ जप्त्वा ततः परम् लक्ष्मीहृदयकम् स्तोत्रम् जपेन्नारायणम् पुनः। पुनर्नारायणम् जप्त्वा पुनर्लक्ष्मीनुतिम् जपेत्। तद्वद्होमादिकम् कुर्यादेतत्सङ्कलितम् शुभम्।
एवम् मध्ये द्विवारेण जपेत् सङ्कलितम् शुभम् लक्ष्मीहृदयके स्तोत्रे सर्वमन्यत्प्रकाशितम् सर्वान् कामानवाप्नोति आधिव्याधिभयम् हरेत् गोप्यमेतत् सदा कुर्यात् न सर्वत्र प्रकाशयेत् इति गुह्यतमम् शास्त्रम् प्रोक्तम् ब्रह्मादिभिः पुरा लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुधीः तस्मात् सर्वप्रयत्नेन साधयेत् गोपयेत् सुधीः यत्रैतत्पुस्तकम् तिष्ठेत् लक्ष्मीनारायणात्मकम् भूतपैशाच वेताल भयम् नैव तु सर्वदा भृगुवारे तथा रात्रौ पूजयेत् पुस्तकद्वयम् सर्वथा सर्वदा स्तुत्यम् गोपयेत् साधयेत् सुधीः गोपनात् साधनान् लोके धन्यो भवति तत्त्वतः। श्रीलक्ष्मीहृदयम् अस्य श्री आद्यादिश्रीमहालक्ष्मीहृदयस्तोत्रमहामन्त्रस्य भार्गवऋषिः अनुष्टुभादिनाना छन्दांसि आद्यादिश्रीमहालक्ष्मी सहित नारायणो देवता श्रीं बीजम् ह्रीं शक्तिः ऐं कीलकम् आद्यादिश्रीमहालक्ष्मी प्रसादसिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम् हस्तद्वयेन कमले धारयन्तीं स्वलीलया हारनूपुरसंयुक्तां महालक्ष्मीं विचिन्तयेत् कौशेयपीतवसनामरविन्दनेत्राम् पद्मद्वयाभयवरोद्यतपद्महस्ताम् उद्यच्छशाङ्कसदृशाम् परमाङ्कसंस्थाम् ध्यायेद्विदीशनतपादयुगाम् जनित्रीम् श्रीलक्ष्मीकमलधारिण्यै सिंहवाहिन्यै स्वाहा। पीतवस्त्राम् सुवर्णाङ्गीम् पद्महस्तद्वयान्विताम् लक्ष्मीम् ध्यात्वेति मन्त्रेण स भवेत् पृथिवीपतिः मातुलुङ्गगदाखेटे पाणौ पात्रम् च बिभ्रति वागलिङ्गम् च मानम् च बिभ्रति नृपमूर्धनि। ॐ श्रीं ह्रीं ऐं वन्दे लक्ष्मीं परशिवमयीं शुद्धजाम्बूनदाभाम् तेजोरूपां कनकवसनां सर्वभूषोज्ज्वलाङ्गीम् बीजापूरं कनककलशं हेमपद्मं दधानाम् आद्यां शक्तिं सकलजननीं सर्वमाङ्गल्ययुक्ताम् श्रीमत्सौभाग्यजननीं स्तौमि लक्ष्मीं सनातनीम् सर्वकामफलावाप्ति साधनैकसुखावहाम् स्मरामि नित्यं देवेशी त्वया प्रेरितमानसः त्वदाज्ञां शिरसा धृत्वा भजामि परमेश्वरीम् समस्तसम्पत्सुखदां महाश्रियम्
समस्तकल्याणकरीं महाश्रियम् समस्तसौभाग्यकरीं महाश्रियम् भजाम्यहं ज्ञानकरीं महाश्रियम् विज्ञानसम्पत्सुखदां महाश्रियम् विचित्रवाग्भूतिकरीं मनोरमाम् अनन्तसौभाग्यसुखप्रदायिनीम् नमाम्यहं भूतिकरीं हरिप्रियाम् समस्तभूतान्तरसंस्थिता त्वम् समस्तभक्तेश्वरि विश्वरूपे तन्नास्ति यत्त्वद्व्यतिरिक्तवस्तु त्वत्पादपद्मं प्रणमाम्यहं श्रीः दारिद्र्यदुःखौघतमो निहन्त्री त्वत्पादपद्मं मयि सन्निधत्स्व दीनार्थिविच्छेदनहेतुभूतैः कृपाकटाक्षैरभिषिञ्च मां श्रीः विष्णुस्तुतिपरां लक्ष्मीं स्वर्णवर्णस्तुतिप्रियाम् वरदाभयदां देवीं वन्दे त्वां कमलेक्षणे अम्ब प्रसीद करुणा परिपूर्णदृष्ट्या मां त्वत्कृपाद्रविणगेहमिमं कुरुष्व आलोकय प्रणतहृद्गतशोकहन्त्री त्वत्पादपद्मयुगलं प्रणमाम्यहं श्रीः शान्त्यै नमोऽस्तु शरणागतरक्षणायै कान्त्यै नमोऽस्तु कमनीयगुणाश्रयायै क्षान्त्यै नमोऽस्तु दुरितक्षयकारणायै धात्र्यै नमोऽस्तु धनधान्यसमृद्धिदायै शक्त्यै नमोऽस्तु शशिशेखरसंस्थितायै रत्यै नमोऽस्तु रजनीकरसोदरायै भक्त्यै नमोऽस्तु भवसागरतारकायै मत्यै नमोऽस्तु मधुसूदनवल्लभायै लक्ष्म्यै नमोऽस्तु शुभलक्षणलक्षितायै सिद्ध्यै नमोऽस्तु सुरसिद्धसुपूजितायै धृत्यै नमोऽस्तु मम दुर्गतिभञ्जनायै गत्यै नमोऽस्तु वरसद्गतिदायकायै देव्यै नमोऽस्तु दिवि देवगणार्चितायै भूत्यै नमोऽस्तु भुवनार्तिविनाशकायै शान्त्यै नमोऽस्तु धरणीधरवल्लभायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवत्सलायै सुतीव्रदारिद्र्यतमोपहन्त्र्यै नमोऽस्तु ते सर्वभयापहन्त्र्यै श्रीविष्णुवक्षस्थलसंस्थितायै नमो नमः सर्वविभूतिदायै जयतु जयतु लक्ष्मीर्लक्षणालङ्कृताङ्गी जयतु जयतु पद्मा पद्मसद्माभिवन्द्या जयतु जयतु विद्या विष्णुवामाङ्कसंस्था जयतु जयतु सम्यक् सर्वसम्पत्करा श्रीः जयतु जयतु देवी देवसङ्गाभिपूज्या जयतु जयतु भद्रा भार्गवी भाग्यरूपा जयतु जयतु नित्या निर्मलज्ञानवेद्या जयतु जयतु सत्या सर्वभूतान्तरस्था जयतु जयतु रम्या रत्नगर्भान्तरस्था जयतु जयतु शुद्धा शुद्धजाम्बूनदाभा जयतु जयतु कान्ता कान्तिमद्भासिताङ्गी
जयतु जयतु शान्ता शीघ्रमागच्छ सौम्ये यस्याः कलायाः कमलोद्भवाद्याः रुद्राश्च शक्रप्रमुखाश्च देवाः जीवन्ति सर्वेऽपि सशक्तयस्ते प्रभुत्वमाप्ताः परमायुषस्ते मुखबीजम् ॐ ह्रां ह्रीं आं यं दुं लं वं विलेखनिटिले विधिर्मम लिपिं विसृज्यान्तरम् त्वया विलिखितव्यमेतदिति तत्फलप्राप्तये तदन्तिकफलस्फुटम् कमलवासिनि श्रीरिमाम् समर्पय समुद्रिकाम् सकलभाग्यसंसूचिकाम् पादबीजम् ॐ आं ईं ऐं कं लं रं कलयाते यथा देवी जीवन्ति सचराचराः तथा सम्पत्करी लक्ष्मी सर्वदा सम्प्रसीद मे यथा विष्णुर्ध्रुवम् नित्यम् स्वकलाम् संन्यवेशयत् तथैव स्वकलाम् लक्ष्मी मयि सम्यक् समर्पय सर्वसौख्यप्रदे देवी भक्तानामभयप्रदे अचलाम् कुरु यत्नेन कलाम् मयि निवेशिताम् मुदास्ताम् मत्पाले परमपदलक्ष्मी स्फुटकला सदा वैकुण्ठश्रीर्निवसतु कलामे नयनयोः वसेत् सत्ये लोके मम वचसि लक्ष्मीर्वरकला श्रियश्वेतद्वीपे निवसतु कलामे स्वकरयोः नेत्रबीजम् ॐ घ्रां घ्रीं घ्रें घ्रैं घ्रौं घ्रौं घ्रं घ्रः तावन्नित्यम् ममाङ्गेषु क्षीराब्धौ श्रीकला वसेत् सूर्याचन्द्रमसौ यावत्तावल्लक्ष्मीपतिश्रियौ सर्वमङ्गलसम्पूर्णा सर्वैश्वर्यसमन्विता आद्यादिश्रीमहालक्ष्मी स्वत्कलामयि तिष्ठतु अज्ञानतिमिरम् हन्तुम् शुद्धज्ञानप्रकाशिका सर्वैश्वर्यप्रदा मेस्तु त्वत्कलामयि संस्थिता अलक्ष्मीम् हरतु क्षिप्रम् तमः सूर्यप्रभा यथा वितनोतु मम श्रेयस्त्वत्कलामयि संस्थिता ऐश्वर्यमङ्गलोत्पत्तिस्त्वत्कलायाम् निधीयते मयि तस्मात् कृतार्थोऽस्मि पात्रमस्मि स्थितेस्तव भवदावेशभाग्यार्हो भाग्यवानस्मि भार्गवी त्वत्प्रसादात् पवित्रोऽहम् लोकमातर्नमोऽस्तु ते पुनासि माम् त्वत्कलयैव यस्मात् अतः समागच्छ ममाग्रतस्त्वम्
परम् पदम् श्रीर्भव सुप्रसन्ना मय्यच्युतेन प्रविशादिलक्ष्मीः श्रीवैकुण्ठस्थिते लक्ष्मी समागच्छ ममाग्रतः नारायणेन सह माम् कृपादृष्ट्यावलोकय सत्यलोकस्थिते लक्ष्मी त्वम् ममागच्छ सन्निधिम् वासुदेवेन सहिता प्रसीद वरदा भव श्वेतद्वीपस्थिते लक्ष्मी शीघ्रमागच्छ सुव्रते विष्णुना सहिता देवी जगन्मातः प्रसीद मे क्षीराम्बुधिस्थिते लक्ष्मी समागच्छ समाधवे त्वत्कृपादृष्टिसुधया सततम् माम् विलोकय रत्नगर्भस्थिते लक्ष्मी परिपूर्णहिरण्मयी समागच्छ समागच्छ स्थित्वाशु पुरतो मम स्थिरा भव महालक्ष्मी निश्चला भव निर्मले प्रसन्नकमले देवी प्रसन्नहृदया भव श्रीधरे श्रीमहालक्ष्मी त्वदन्दस्थम् महानिधिम् शीघ्रमुद्धृत्य पुरतः प्रदर्शय समर्पय वसुन्धरे श्रीवसुदेवसुतोऽघ्रिकृपामयी त्वत्कुक्षिगत सर्वस्वम् शीघ्रम् मे सम्प्रदर्शय विष्णुप्रिये रत्नगर्भे समस्तफलदे शिवे त्वद्गर्भगत हेमादीन् सम्प्रदर्शय दर्शय रसातलगते लक्ष्मी शीघ्रमागच्छ मे पुरः न जाने परमम् रूपम् मातर्मे सम्प्रदर्शय आविर्भव मनोवेगात् शीघ्रमागच्छ मे पुरः मा वत्सभैरिघेत्युक्त्वा कामम् गौरिव रक्ष माम् देवि शीघ्रम् ममागच्छ धरणी गर्भसंस्थिते मातस्त्वद्भृत्य भृत्योऽहम् मृगये त्वाम् कुतूहलात् उत्तिष्ठ जागृहि मयि समुत्तिष्ठ सुजागृहि अक्षय्यान् हेमकलशान् सुवर्णेन सुपूरितान् निक्षेपान् मे समाकृष्य समुद्धृत्य ममाग्रतः समुन्नतानना भूत्वा सम्यग् देहि धरातलात् मत्सन्निधिम् समागच्छ मदाहितकृपारसा प्रसीद श्रेयसाम् दोग्ध्रीलक्ष्मीर्मे नयनाग्रतः अत्रोपविश्य लक्ष्मी त्वम् स्थिरा भव हिरण्मयी सुस्थिरा भव सम्प्रीत्या प्रसन्ना वरदा भव आनीतांस्तु त्वया देवी निधीन् वै सम्प्रदर्शय अद्य क्षणेन सहसा दत्त्वा संरक्ष माम् सदा मयि तिष्ठ तथा नित्यम् यथेन्द्रादिषु तिष्ठसि अभयम् कुरु मे देवी महालक्ष्मी नमोऽस्तु ते समागच्छ महालक्ष्मी शुद्धजाम्बूनदस्थिते प्रसीद पुरतस्थित्वा प्रणतम् माम् विलोकय लक्ष्मीर्भुवङ्गता भासि यत्र यत्र हिरण्मयी तत्र तत्र स्थिता त्वम् मे तव रूपम् प्रदर्शय क्रीडन्ती बहुधा भूमौ परिपूर्णकृपामयी मम मूर्धनि ते हस्तमविलम्बितमर्पय
फलभाग्योदये लक्ष्मी समस्तपुरवासिनी प्रसीद मे महालक्ष्मी परिपूर्णमनोरथे अयोध्यादिषु सर्वेषु नगरेषु समास्थिते वैभवैर्विविधैर्युक्तैः समागच्छ मुदान्विते समागच्छ ममाग्रे भव सुस्थिरा करुणारसनिष्यन्द नेत्रद्वयविलासिनी सन्निधत्स्व महालक्ष्मी त्वत्पाणिं मम मस्तके करुणासुधया मां त्वम् अभिषिच्य स्थिरं कुरु सर्वराजगृहे लक्ष्मी समागच्छ बलान्विते स्थित्वा शुपुरतो मेद्य प्रसादेनाभयं कुरु सादरं मस्तके हस्तं मम त्वं कृपयार्पय सर्वराजस्थिते लक्ष्मी त्वत्कलामयि तिष्ठतु आद्यादिश्रीमहालक्ष्मी विष्णुवामाङ्कसंस्थिते प्रत्यक्षं कुरु मे रूपं रक्ष मां शरणागतम् प्रसीद मे महालक्ष्मी सुप्रसीद महाशिवे अचला भव सुप्रीता सुस्थिरा भव मद्गृहे यावत्तिष्ठन्ति वेदाश्च यावच्चन्द्रदिवाकरौ यावद्विष्णुश्च यावत्त्वं तावत् कुरु कृपां मयि चान्द्रीकला यथा शुक्ले वर्धते सा दिने दिने तथा दया ते मय्येव वर्धतामभिवर्धताम् यथा वैकुण्ठनगरे यथा वै क्षीरसागरे तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह योगिनां हृदये नित्यं यथा तिष्ठसि विष्णुना तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह नारायणस्य हृदये भवति यथास्ते नारायणोऽपि तव हृत्कमले यथास्ते नारायणस्त्वमपि नित्यमुभौ तथैव तौ तिष्ठतां हृदि ममापि दयान्वितौ श्रीः विज्ञानवृद्धिं हृदये कुरु श्रीः सौभाग्यवृद्धिं कुरु मे गृहे श्रीः दयासुवृष्टिं कुरुतां मयि श्रीः सुवर्णवृष्टिं कुरु मे करे श्रीः न मां त्यजेथाश्रितकल्पवल्ली सद्भक्तिचिन्तामणिकामधेनो न मां त्यजेथा भव सुप्रसन्ने गृहे कळत्रेषु च पुत्रवर्गे कुक्षिबीजम् आद्यादिमाये त्वमजाण्डबीजम् त्वमेव साकार निराकृतिस्त्वम् त्वया धृताश्चाब्जभवाण्डसङ्घाः चित्रं चरित्रं तव देवि विष्णोः ब्रह्मरुद्रादयो देवा वेदाश्चापि न शक्नुयुः
महिमानं तव स्तोतुम् मन्दोऽहं शक्नुयाम् कथम् अम्ब त्वद्वत्सवाक्यानि सूक्तानि यानि च तानि स्वीकुरु सर्वज्ञे दयालुत्वेन सादरम् भवतीं शरणं गत्वा कृतार्था स्युः पुरातनाः इति संचिन्त्य मनसा त्वामहं शरणं व्रजे अनन्तानित्यसुखिनस्त्वद्भक्तास्त्वत्परायणाः इति वेदप्रमाणाद्धि देवि त्वां शरणं व्रजे तव प्रतिज्ञा मद्भक्ता न नश्यन्तीत्यपि क्वचित् इति संचिन्त्य प्राणान् सन्धारयाम्यहम् त्वदधीनस्त्वहं मातस्त्वत्कृपा मयि विद्यते यावत् सम्पूर्णकामस्याम् तावद्देहि दयानिधे क्षणमात्रम् न शक्नोमि जीवितम् त्वत्कृपां विना न हि जीवन्ति जलजा जलम् त्यक्त्वा जलाश्रयाः यथा हि पुत्रवात्सल्या जननी प्रस्नुतस्तनी वत्सं त्वरितमागत्य सम्प्रीणयति वत्सला यदि स्यात् तव पुत्रोऽहं माता त्वं यदि मामकी दयापयोधरस्तन्य सुधाभिरभिषिञ्च माम् मृग्यो न गुणलेशोऽपि मयि दोषैकमन्दिरे पांसूनाम् वृष्टिबिन्दूनाम् दोषानाम् च न मे मतिः पापिनामहमेकाग्रो दयालूनाम् त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये विधिनाहं न सृष्टश्चेद् न स्यात् तव दयालुता आमयो वा न सृष्टश्चेदौषधस्य वृथोदयः कृपामदग्रजा किं ते अहं किं वा तदग्रजः विचार्य देहि मे वित्तं तव देवी दयानिधे मातापिता त्वं गुरुसद्गतिश्रीः त्वमेव सञ्जीवनहेतुभूता अन्यं न मन्ये जगदेकनाथे त्वमेव सर्वं मम देवि सत्यम् हृदयबीजम् ॐ घ्रां घ्रीं घ्रूं घ्रैं घ्रौं घ्रः हुं फट् कुरु स्वाहा आद्यादिलक्ष्मीर्भव सुप्रसन्ना विशुद्धविज्ञानसुखैकदोग्ध्री अज्ञानहन्त्री त्रिगुणातिरिक्ता प्रज्ञाननेत्री भव सुप्रसन्ना अशेषवाग्जाड्यमलापहन्त्री नवं सुष्टु सुवाक्यदायिनी ममैव जिह्वाग्रसुरङ्गवर्तिनी भव प्रसन्ना वदने च मे श्रीः समस्तसम्पत्सु विराजमाना समस्ततेजस्सु विभासमाना विष्णुप्रिये त्वं भवदीप्यमाना वाग्देवता मे वदने प्रसन्ना सर्वप्रदर्शे सकलार्थदे त्वम् प्रभासु लावण्यदया प्रदोग्ध्री
सुवर्णदे त्वम् सुमुखी भव श्रीः हिरण्मयी मे नयने प्रसन्ना सर्वार्थदा सर्वजगत्प्रसूतिः सर्वेश्वरी सर्वभयापहन्त्री सर्वोन्नता त्वम् सुमुखी च नः श्रीः हिरण्मयी मे भव सुप्रसन्ना समस्तविघ्नौघविनाशकारिणी समस्तभक्तोद्धरणे विचक्षणा अनन्तसम्मोदसुखप्रदायिनी हिरण्मयी मे नयने प्रसन्ना देवि प्रसीद दयनीयतमाय मह्यम् देवाधिनाथ भव देवगणादिवन्द्ये मातस्तथैव भव सन्निहितादृशोर्मे पत्या समम् मम मुखे भव सुप्रसन्ना मा वत्स भैरभयदानकरोऽर्पितस्ते मौळौ ममेति मयि दीनजनानुकम्पे मातः समर्पय मुदा करुणाकटाक्षम् माङ्गल्यबीजमिह नः सृज जन्म मातः कण्ठबीजम् ॐ श्रां श्रीं श्रूं श्रैं श्रौं श्रं श्रः कटाक्षैः कामधुक्तव मनस्तु चिन्तामणिः करः सुरतरुः सदा नवनिधिस्त्वमेवेन्दिरे भवेत्तव दयारसो मम रसायनम् चान्वहम् मुखम् तव कलानिधिर्विविधवाञ्छितार्थप्रदम् यथा रसस्पर्शनतो यशोऽपि सुवर्णता स्यात् कमले तथा ते कटाक्षसंस्पर्शनतो जनानाम् अमङ्गलानामपि मङ्गलत्वम् देहीति नास्तीति वचः प्रवेशात् भीतो रमे त्वाम् शरणम् प्रपद्ये अतः सदास्मिन्नभयप्रदा त्वम् सहैव पत्या मम सन्निधेहि कल्पद्रुमेण मणिना सहिता सुरम्या श्रीस्ते कलामयि रसेन रसायनेन आस्तामतो मम च धृक्करपाणिपाद स्पृष्ट्या सुवर्णवपुषस्थिरजङ्गमा स्युः आद्यादिविष्णो स्थिरधर्मपत्नी त्वमम्ब पत्या मम सन्निधेहि आद्यादिलक्ष्मी त्वदनुग्रहेण पदे पदे मे निधिदर्शनम् स्यात् आद्यादिलक्ष्मी हृदयम् पठेद्यः स राज्यलक्ष्मीमचलाम् तनोति महादरिद्रोऽपि भवेद्धनाढ्यः तदन्वये श्रीस्थिरताम् प्रयाति यस्य स्मरणमात्रेण तुष्टा स्याद्विष्णुवल्लभा तस्याभीष्टम् ददात्याशूतम् पालयति पुत्रवत् इदम् रहस्यम् हृदयम् सर्वकामफलप्रदम् जपः 500 तु पुरश्चरणमुच्यते त्रिकालमेककालम् वा नरो भक्तिसमन्वितः
यः पठेत् शृणुयाद्वापि स याति परमां श्रियम् महालक्ष्मीं समुद्दिश्य निशि भार्गववासरे इदं श्रीहृदयं जप्त्वा पञ्चवारं धनी भवेत् अनेन हृदयेनान्नं गर्भिण्या अभिमन्त्रितम् ददाति तत्कुले पुत्रो जायते श्रीपतिः स्वयम् नरेणाप्यथवा नार्या लक्ष्मी हृदयमन्त्रिते जले पीते च तद्वंशे मन्दभाग्यो न जायते य आश्वयुग्मासि च शुक्लपक्षे रमोत्सवे सन्निहिते च भक्त्या पठेत् तथैकोत्तरवारवृद्ध्या लभेत सौवर्णमयीं सुवृष्टिम् य एकभक्त्यान्वहमेकवर्षम् विशुद्धधीः सप्ततिवारजापि समन्दभाग्योऽपि रमाकटाक्षात् भवेत् सहस्राक्षशताधिकश्रीः श्रीशाङ्घ्रिभक्तिम् हरिदासदास्यम् प्रसन्नमन्त्रार्थदृढैकनिष्ठाम् गुरोः स्मृतिम् निर्मलबोधबुद्धिम् प्रदेहि मातः परमम् पदम् श्रीः पृथ्वीपदित्वम् पुरुषोत्तमत्वम् विभूतिवासम् विविधार्थसिद्धिम् सम्पूर्णकीर्तिम् बहुवर्षभोगम् प्रदेहि मे लक्ष्मि पुनः पुनस्त्वम् वादार्थसिद्धिम् बहुलोकवश्यम् वयस्थिरत्वम् ललनासुभोगम् पौत्रादिलब्धिम् सकलार्थसिद्धिम् प्रदेहि मे भार्गवि जन्म जन्मनि सुवर्णवृद्धिम् कुरु मे गृहे श्रीः सुधान्यवृद्धिम् कुरु मे गृहे श्रीः कल्याणवृद्धिम् कुरु मे गृहे श्रीः विभूतिवृद्धिम् कुरु मे गृहे श्रीः शिरोबीजम् ॐ यं हं कं लं वं श्रीं ध्यायेल्लक्ष्मीं प्रहसितमुखीं कोटिबालार्कभासाम् विद्युद्वर्णाम्बरवरधराम् भूषणाढ्याम् सुशोभाम् बीजापूरम् सरसिजयुगम् बिभ्रतीम् स्वर्णपात्रम् भर्त्रायुक्ताम् मुहुरभयदाम् मह्यमप्यच्युतश्रीः श्रीनारायणहृदयम् अस्य श्रीनारायणहृदयस्तोत्रमहामन्त्रस्य भार्गवऋषिः अनुष्टुप्छन्दः लक्ष्मीनारायणो देवता नारायणप्रीत्यर्थे जपे विनियोगः अथ ध्यानम् उद्यदादित्यसङ्काशम् पीतवासम् चतुर्भुजम् शङ्खचक्रगदापाणिम् ध्यायेल्लक्ष्मीपतिम् हरिम्
त्रैलोक्याधारचक्रम् तदुपरि कमठम् तत्र चानन्दभोगी तन्मध्ये भूमिपद्माङ्कुशशिखरदलम् कर्णिकाभूतमेरुम् तत्रत्यम् शान्तमूर्तिम् मणिमयमकुटम् कुण्डलोद्भासिताङ्गम् लक्ष्मीनारायणाख्यम् सरसिजनयनम् सन्ततम् चिन्तयामः। अस्य श्रीनारायणहृदयस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप्छन्दः नारायणो देवता नारायणप्रीत्यर्थे जपे विनियोगः नारायणः परम् ज्योतिरात्मा नारायणः परः नारायणः परम् ब्रह्म नारायण नमोऽस्तु ते नारायणः परो देवो दाता नारायणः परः नारायणः परो ध्याता नारायण नमोऽस्तु ते नारायणः परम् धाम ध्यानम् नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तु ते नारायणः परो देवो विद्या नारायणः परः विश्वम् नारायणः साक्षात् नारायण नमोऽस्तु ते नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते रविर्नारायणस्तेजश्चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोऽस्तु ते नारायण उपास्य स्याद्गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते नारायणः फलम् मुख्यम् सिद्धिर्नारायणः सुखम् हरिर्नारायणः शुद्धिर्नारायण नमोऽस्तु ते निगमावेदितानन्दकल्याणगुणवारिधे नारायण नमस्तेऽस्तु नरकार्णवतारक जन्म मृत्युजरा व्याधि पारतन्त्र्यादिभिः सदा दोषैरस्पृष्टरूपाय नारायण नमोऽस्तु ते वेदशास्त्रार्थविज्ञान साध्यभक्त्येकगोचर नारायण नमस्तेऽस्तु मामुद्धर भवार्णवात् नित्यानन्दमहोदार परात्पर जगत्पते नारायण नमस्तेऽस्तु मोक्षसाम्राज्यदायिने आब्रह्मस्तम्भपर्यन्तमखिलात्ममहाश्रया सर्वभूतात्मभूतात्मन्नारायण नमोऽस्तु ते पालिताशेषलोकाय पुण्यश्रवणकीर्तना नारायण नमस्तेऽस्तु प्रलयोदकशायिने निरस्त सर्वदोषाय भक्त्यादिगुणदायिने नारायण नमस्तेऽस्तु त्वाम् विना न हि मे गतिः धर्मार्थकाममोक्षाख्य पुरुषार्थप्रदायिने
नारायण नमस्तेऽस्तु पुनस्तेऽस्तु नमो नमः। अथ प्रार्थना। नारायण त्वमेवासीदहराख्ये हृदि स्थितः। प्रेरिता प्रेर्यमाणानाम् त्वया प्रेरितमानसः। त्वदाज्ञाम् शिरसा कृत्वा भजामि जनपावनम्। नानोपासनमार्गाणाम् भवकृद्भावबोधकः। भावार्थकृद्भवातीतो भवसौख्यप्रदो मम। त्वन्मायामोहितम् विश्वम् त्वयैव परिकल्पितम्। त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी। त्वमेव ताम् पुरस्कृत्य मम कामान् समर्थय। न मे त्वदन्यस्त्रातास्ति त्वदन्यम् न हि दैवतम्। त्वदन्यम् न हि जानामि पालकम् पुण्यवर्धनम्। यावत् सांसारिको भावो मनस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वथा सर्वदा विभो। पापिनामहमेकाग्र्यो दयाळूनाम् त्वमग्रणीः। दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये। त्वयाहम् नैव सृष्टश्चेन्न स्यात् तव दयालुता। आमयो वा न सृष्टश्चेदौषधस्य वृथोदयः। पापसङ्गपरिश्रान्तः पापात्मा पापरूपधृक्। त्वदन्यः कोऽत्र पापेभ्यस्त्रातास्ति जगतीतले। त्वमेव माता च पिता त्वमेव। त्वमेव बन्धुश्च सखा त्वमेव। त्वमेव सेव्यश्च गुरुस्त्वमेव। त्वमेव सर्वम् मम देवदेव। प्रार्थनादशकम् चैव मूलाष्टकमतः परम्। यः पठेत् शृणुयान्नित्यम् तस्य लक्ष्मी स्थिरा भवेत्। नारायणस्य हृदयम् सर्वाभीष्टफलप्रदम्। लक्ष्मीहृदयकम् स्तोत्रम् यदि चैतद्विना कृतम् तत्सर्वम् निष्फलम् प्रोक्तम्। लक्ष्मीः क्रुध्यति सर्वदा। एतत्सङ्कलितम् स्तोत्रम् सर्वाभीष्टफलप्रदम्। जपेत् सङ्कलितम् कृत्वा सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयमादौ जप्त्वा ततः परम्। लक्ष्मीहृदयकम् स्तोत्रम् जपेन्नारायणम् पुनः। पुनर्नारायणम् जप्त्वा पुनर्लक्ष्मीनुतिम् जपेत्। तद्वद्होमादिकम् कुर्यादेतत्सङ्कलितम् शुभम्। एवम् मध्ये द्विवारेण जपेत् सङ्कलितम् शुभम्। लक्ष्मीहृदयके स्तोत्रे सर्वमन्यत् प्रकाशितम्। सर्वान् कामानवाप्नोति आधिव्याधिभयम् हरेत्। गोप्यमेतत् सदा कुर्यात् न सर्वत्र प्रकाशयेत्। इति गुह्यतमम् शास्त्रम् प्रोक्तम् ब्रह्मादिभिः पुरा। लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुधीः।
तस्मात् सर्वप्रयत्नेन साधयेत् गोपयेत् सुधीः यत्रैतत्पुस्तकम् तिष्ठेत् लक्ष्मीनारायणात्मकम् भूतपैशाच वेताल भयम् नैव तु सर्वदा भृगुवारे तथा रात्रौ पूजयेत् पुस्तकद्वयम् सर्वथा सर्वदा स्तुत्यम् गोपयेत् साधयेत् सुधीः गोपनात् साधनान् लोके धन्यो भवति तत्त्वतः।